अथ द्विसप्ततितमोऽध्यायः। वृश्चिकराशेः ज्येष्ठनक्षत्रस्य प्रथमचरणम्। शिव उवाच। ब्राह्मणो वसति ह्येको महाराष्ट्रपुरे शुभे, स वेदपाठनिरतो वेदपाठं सदा करोत्। तडागं खानयामास, तत्र द्रव्यं च लब्धवान्। द्रव्यस्यार्थे तदा देवी विग्रहो भ्रातरः प्रति। भ्राता तस्य महादेवी द्रव्यार्थे भक्षितं विषम्। बहुकाले तदा देवी व्ययं सर्वे धनं कृतं। ततश्च पञ्चतां यातो ब्राह्मणश्च सुरेश्वरी। यमदूतैर्महाघोरे नरके देवि कर्दमे। 6 वर्षसहस्राणि निक्षिप्तश्च यमाज्ञया, भुक्त्वा नरकजं दुःखं काकयोनिरभूत् पुनः। पुनर्मानुषयोनिश्च पुत्रकन्या विवर्जितः। पूर्वजन्मनि भो देवी भ्रात्रंशं नैव दत्तवान्। तेन पापेन भो देवी महारोगसमुद्भवः। अस्य शान्तिं प्रवक्ष्यामि, शृणु त्वं गिरिजेवरे। गृहवित्ताष्टमं भागं पुण्यकार्यं च कारयेत्। वापीकूपतडागादि जीर्णोद्धारं प्रयत्नतः। प्रतिमां कारयेत् देवी स्वर्णपञ्चदशस्य तु। भ्रातृश्चित्रं तदा देवी पूजयित्वा यथाविधि। गन्धधूपादिभिर्देवी भूषणैर्विविधैरपि। गायत्री लक्षजाप्येन दशांशहवनेन तु। प्रयागे मकरे स्नानं सर्वपापक्षयो भवेत्। ब्राह्मणाय ततो दद्यात् गां च दद्यात् पयस्विनीं। भूमिं वृत्तिकरीं दद्यात् पुत्रपौत्रानुयायिनीम्। अश्वदानं ततो दद्यात् ब्राह्मणान् भोजयेततः। एवं कृते वरारोहे पुत्रो भवति नान्यथा। व्याधिस्तस्य निवर्तेत, काकवन्ध्या लभेत् सुतम्। मृतवत्सा लभेत् पुत्रम्, चिरञ्जीविनमुत्तमम्। इति 2सप्ततितमोऽध्यायः।